जपाकुसुमसङ्गाशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापज्ञं प्रणतोऽस्मि दिवाकरम् दधिशङ्गुतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमम् शम्भोर्मुकुटभूषणम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् प्रियं गुलीकलिकाश्यामम् रूपेणा प्रतिमं बुदं सौम्यं सौम्यगुणोपेतं तं बुदं प्रणमाम्यहं देवानां च च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशम् तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रविपुत्र यमाग्रजं छायामार्थाण्डसम्भूतं तं न अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतम् तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्गाशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति यप्पडे सुमाहितः दिवावाय दिवारात्रो यदिवारात्रौ विघ्नशान्तिर्भविष्यति नरनारीनृपाणां च भवेदु स्वप्ननाशनम् ऐश्वर्यमतुलं तेषा आयुरारोग्यपुष्टिवर्धनं गृहनक्षत्रजापीढा सदस्काराग्निसमुद्भवा ताः सर्वप्रशमं यान्ति व्यासो भ्रूतेन संशयः जिपाकुसुमसङ्गाशम् काश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं प्रणतोऽस्मि दिवाकरम् दधि शङ्गुतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम् धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् प्रियं गुलीकलिकाश्यामं रूपेणा प्रतिमम्बुदम् सौम्यं सौम्यगुणोपेतं तं भुतं प्रणमाम्यहम् देवानां च च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छायामार्थाण्डसम्भूतं तं न अर्धकायं महावीर्यं चन्द्रादित्यवि